श्रीगुरुभ्यो नमः। हरिः ओम्। अथ अथर्ववेदस्य अग्निः सूक्तम्। ॐ ऊर्ध्वा अस्य समिधो भवन्त्यूर्ध्वा शुक्रा शोचिंस्यग्नेः द्युमत्तमा शुक्रतीकसु ससूनुस्तनूनपादसूरो भूरिपाणिः देवो देवेषु देवः पथो आनक्तिमध्वा घृतेन मध्वा यज्ञं नक्ष्यति प्रीणानो नरसांसो अग्नि सुकृद्देवः साविता विश्ववारः अच्छायमे दिशवसा घृता चिदीडा नो वह्निर्नमसा अग्निसृजो अध्वरेषु प्रयुक्षु स यक्षदस्य महिमानामग्रेः तरीमन्द्रासु प्रयुक्षु शवश्चादिष्ठन् वसुधातरश्च द्वारो देवीरन्वस्य विश्वे व्रतं रक्ष्यन्ति विश्वा उरुव्यचासाग्नेर्धाम्ना पत्यमाने आशुष्वयन्ति यजते उपागे उषासानक्तेमं यज्ञमोतामध्वरन्नाः दैवाहोतार ऊर्ध्वम् अध्वरन्नोऽग्नेर्जिह्वा विगृह्णत घृणुता न स्वष्टये तिस्रो देवीर्बर्हिरेदं सदन्तामीडा सरस्वती महिभारती गृणाना तन्नस्तुरीमपुत्वन्तपुरुक्षु देवत्वष्टारायस्पोषं विश्यनाभीमस्य वनस्पतेव सृजारराणः मना देवेभ्यो अग्निर्हव्यं साविता स्वादयतु अग्ने स्वाहा कृणुहि जातवेदः इंद्राय यज्ञं विश्वे देवाः हविरिदं जुषन्ताम्। अथ अथर्ववेदस्य दीर्घायुः सूक्तम्। ॐ नवप्राणान्नवभिः सम्मीमीते दीर्घायुत्वाय शतसारदाय हरिते त्रीणि रजते त्रीण्यस्मिन् त्रीणि तपसाभिष्ठितानि अग्निः सूर्यश्चन्द्रमा भूमिरापो द्यौरन्तरिक्षं प्रदिशो दिशश्च आर्तवारुतुभिः संविधाना अनेन मातृवृता पारयन्तु त्रयःपोषास्त्रिवृती श्रयन्ता मनक्तु पूषा पयसा घृतेन अन्नस्य भूमा पुरुषस्य भूमा भूमा पशूना त इह श्रायन्ताम् इमादित्या वसूना समुक्षते ममग्ने वर्धयवा वृधानः इममिन्द्रसं सृज वीर्येणास्मिन् त्रिवृत्सायतां पोषयिष्णु भूमिष्ट्वा पातु हरितेन विश्व हृदग्नेऽपि पत्वर्यस्या सजोषाः धीरुद्भीष्टे अर्जुनं संविधानं दक्ष्यं दधातु सुमनस्यमानं त्रेधा जातं जन्मनेदं हिरण्यमग्नेरेकं प्रियतमं बभूव सोमस्मैकं हिंस तस्य परापतत्
अपामेकं वेदसाम्रेत आहुस्तत्ते हिरण्यत्रिवृदास्त्वायुधे त्रयायुषं जमदग्ने गस्यवस्य त्रयायुषं त्रेधामृदस्य जक्ष्याणं त्रीण्यायुषिते करम् त्रयस्युपर्णा त्रिवृदा यदायन्नेकाक्षरमाभिषं भूयासक्राः प्रत्यौहनामृत्युममृतेन साकमन्तर्दधानादुरितानि विश्वा दिवस्त्वा पातु हरितं मध्या त्वा पात्युर्जूनम् भूम्या अयमस्मं पातु प्रागादेवपुरा अयम् इमास्तिस्रो देवपुरास्तास्त्वा रक्ष्यन्तु सर्वतः तास्त्वं बिभ्रद्वर्चस्व्युष्युत्तारो द्विषतां भाव पुरं देवानाममृतं हिरण्य ओय आवेधे प्रथमो देवो अग्रे तस्यै नमो दश प्राची कृणोम्यनुमन्यता त्रिवृदावधे मे आत्वा श्रुतत्वर्यमा पूषा बृहस्पतिः अहरजातस्य यन्नाम तेन त्वाति श्रुतामसि ऋतुभ्युष्ट्वार्तवीरायुषे वर्चसे त्वा संवत्सरस्य तेजसा तेन संहानो कृणोषि संवत्सरं तेजसा तेन संहानो कृण्वसि घृतादुल्लुप्तं मधुना समक्तं भूमिर्दृम्हच्युतापारहिष्णु भिन्दन् सपत्नानधराश्च कृण्वदामारोहमहते सौभागाय हरिः ओम्।